श्रीगणेशाय नमः। ॐ श्रीसरस्वत्यै नमः। ॐ श्रीगुरुभ्यो नमः। ॐ नमो नारायणाय। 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 ॐ ऋतगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। हरि ओम, सुप्रभातम। After Shuklam Bharadaram, we will chant the 15 shlokas which we chanted yesterday and then proceed. Om Shuklam Bharadharam Vishnum Shashivarnam Chaturbhujam Prasannavadanam Dhyayet Sarva Vighnopashantaye. 31 to 45. अमृतांशूद्भवो भानुशशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतिथः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः
सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरोरोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः Please repeat. विस्तारस्थावरस्थाणुः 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 प्रमाणं बीजमव्ययम् प्रमाणं बीजमव्ययम् प्रमाणं बीजमव्ययम् विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो अर्थोऽनर्थो महाकोशो अर्थोऽनर्थो महाकोशो महाभोगो महाधनः महाभोगो महाधनः महाभोगो महाधनः अर्थोऽनर्थो महाकोशो महाभोगो महाधनः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूः अनिर्विण्णस्थविष्ठो भूः अनिर्विण्णस्थविष्ठो भूः धर्मयूपो महामखः धर्मयूपो महामखः धर्मयूपो महामखः अनिर्विण्णस्थविष्ठो भूर्धर्मयूपो महामखः. Remember, the first time please don't chant. Please don't chant mentally also. Listen carefully and the next 2 times chant along. Nakshatranemirnakshatri Nakshatranemirnakshatri Nakshatranemirnakshatri
नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः क्षमः क्षामः समीहनः क्षमः क्षामः समीहनः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः अनिर्विण्णस्थविष्ठो भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञ इज्यो महेज्यश्च रिमेम्बर इज्यो महेज्यश्च यज्ञ इज्यो महेज्यश्च यज्ञ इज्यो महेज्यश्च यज्ञ इज्यो महेज्यश्च क्रतुः सत्रं सताङ्गतिः क्रतुः सत्रं सताङ्गतिः क्रतुः सत्रं सताङ्गतिः यज्ञ इज्यो महेज्यश्च क्रतुः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वदर्शी विमुक्तात्मा सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सर्वज्ञो ज्ञानमुत्तमम् सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् यज्ञ इज्यो महेज्यश्च क्रतुः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुव्रतः सुमुखः सूक्ष्मः सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् सुघोषः सुखदः सुहृत् सुघोषः सुखदः सुहृत्. This requires a little bit of breath. Therefore, you need to take a good breath before starting. सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरोजितक्रोधो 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 वीरबाहुर्विदारणः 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 मनोहरोजितक्रोधो वीरबाहुर्विदारणः सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्वापनस्ववशो व्यापी स्वापनस्ववशो व्यापी स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत्
नैकात्मा नैककर्मकृत् नैकात्मा नैककर्मकृत् स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी वत्सरो वत्सलो वत्सी वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः रत्नगर्भो धनेश्वरः रत्नगर्भो धनेश्वरः वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुब्धर्मकृद्धर्मी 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 सदसत्क्षरमक्षरम् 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 धर्मगुब्धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुः अविज्ञाता सहस्रांशुः अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः विधाता कृतलक्षणः विधाता कृतलक्षणः अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः धर्मगुब्धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिस्सत्त्वस्थः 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 सिंहो भूतमहेश्वरः सिंहो भूतमहेश्वरः सिंहो भूतमहेश्वरः Remember, please chant it as Simho, not Simho. Alright, I keep repeating because this is a very, very, very common habitual mistake. So please take care. Gabhastine Simho Bhuta Maheshwaraha Adidevo Mahadevo Adidevo Mahadevo Adidevo Mahadevo Devesho Devabhridguruhu Devesho Devabhridguruhu Devesho Devabhridguruhu Adidevo Mahadevo Devesho Devabhridguruhu Gabhastine Missattvastha
सिद्धः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता उत्तरो गोपतिर्गोप्ता उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः ज्ञानगम्यः पुरातनः ज्ञानगम्यः पुरातनः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता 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 कपीन्द्रो भूरिदक्षिणः कपीन्द्रो भूरिदक्षिणः कपीन्द्रो भूरिदक्षिणः Whenever while splitting the pada, if there is a long vowel, there is a tendency to elongate it before the next pada. While learning, when I cut the pada, it is okay. Like for example here, Sharira Bhuta Bhrit Bhokta. While cutting, you slightly give it a logical end. But when you chant together, it should not be elongated too much. Sharira Bhuta Bhrit Bhokta Kapindro Bhuri Dakshinaha. So we have to make a clear mention of the long vowel. At the same time, it should not be elongated too much. Sharira Bhuta Bhrit Bhokta Kapindro Bhuri Dakshinaha. The same case, even earlier we have chanted, but I thought I'll make a mention here. Uttaro gopatirgopta jnanagamyah puratanaha sharira bhuta bhridbhokta kapindro bhuri dakshinaha somapomritapas somaha somapomritapas somaha somapomritapas somaha purujit purusattamaha purujit purusattamaha purujit purusattamaha somapomritapas somah purujit purusattamaha vinayojaya satyasandho vinayojaya satyasandho vinayojaya satyasandho dasharhas sattvatam patihi dasharhas sattvatam patihi dasharhas sattvatam patihi vinayojaya satyasandho dasharhas sattvatam patihi somapomritapas somah purujit purusattamaha vinayojaya satyasandho dasharhas sattvatam patihi जीवो विनयिता साक्षी जीवो विनयिता साक्षी
जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः मुकुन्दो मितविक्रमः मुकुन्दो मितविक्रमः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा अम्भो निधिरनन्तात्मा अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः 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 अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाव्यो अजो महार्हः स्वाभाव्यो अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः जितामित्रः प्रमोदनः जितामित्रः प्रमोदनः अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः आनन्दो नन्दनो नन्दः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः महर्षिः कपिलाचार्यः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः कृतज्ञो मेदिनीपतिः कृतज्ञो मेदिनीपतिः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो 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 महाशृङ्गः कृतान्तकृत् महाशृङ्गः कृतान्तकृत् महाशृङ्गः कृतान्तकृत् त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महर्षिः
कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः महावराहो गोविन्दः महावराहो गोविन्दः सुषेणः कनकाङ्गदी सुषेणः कनकाङ्गदी सुषेणः कनकाङ्गदी. Here a little careful one has to be, otherwise out of habit we will say kanakangadihi. It is kanakangadi. There is no visarga there. महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुह्यो गभीरो गहनो गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः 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 गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधास्वाङ्गोजितः कृष्णो वेधास्वाङ्गोजितः कृष्णो वेधास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः दृढः सङ्कर्षणोच्युतः दृढः सङ्कर्षणोच्युतः वेधास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः वरुणो वारुणो वृक्षः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः पुष्कराक्षो महामनाः पुष्कराक्षो महामनाः. This va shabda some people pronounce as va. There is no letter or sound as va. It is va. Alright. If you had been chanting Varuno, then a slight change has to be done. Varuno. You can look at my lip properly. Varuno, not Varuno. Alright. Varuno varuno vrikshah pushkaraksho mahamanaha vedhasvangojitah krishno dridhah sankarshanochyutah varuno varuno vrikshah pushkaraksho mahamanaha भगवान् भगहानन्दी भगवान् भगहानन्दी भगवान् भगहानन्दी वनमाली हलायुधः वनमाली हलायुधः
वनमाली हलायुधः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः आदित्यो ज्योतिरादित्यः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः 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 आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः. Now we will chant the new portion, 15 shlokas together. विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञ इज्यो महेज्यश्च क्रतुः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरुजित्पुरुषत्तमः विनयो जयः सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दोमितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्च
चक्रगदाधरः वेधास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः. We will continue tomorrow. Yesterday, we had talked about the 30-day Parayanam, Corona Roga Upashamanartham. Please involve as many as possible. You will have to send that poster which you have already got, the video, and call them. Why? Because they would not have seen. So you must call them and tell them, we have sent you a poster and video. Did you check that? You should ask them. And then you should tell, can you please share it with all your contacts? Otherwise, we know what happens. They check this one, oh, beautiful program, wonderful program. And they also reply to us, I am going to join. Thank you for such a good opportunity. Like that, very good words they say. But then they have to share. All right? So, Samashti Sankalpa is very powerful. We will all do this for the sake of Loka. For the sake of the whole globe. We will do this. Therefore, please put in an effort to share. Thank you. Om Shanti Shanti Shanti. Harihi Om. Shri Gurubhyo Namaha. Harihi Om.